വെൽക്കം ടു സിമ്പിൾ വേൾഡ് ഓഫ് സംസ്കൃത്. സംസ്കൃത പ്രഭാഷണത്തിൽ ഉപയോഗിക്കാവുന്ന ഏറ്റവും പുതിയൊരു വിഷയവുമായിട്ടാണ് ഇന്ന് വന്നിരിക്കുന്നത്. ഭൂസ്ഖലനസ്യ കാരണാനി പരിഹാരമാർഗാഹ. ഉരുൾപൊട്ടലിനുള്ള കാരണങ്ങളും പരിഹാരമാർഗങ്ങളും എന്നാണ് അർത്ഥം. അപ്പോൾ നമുക്ക് ആരംഭിക്കാം. ഓക്കെ. ആദരണീയാः അധ്യാപകാः, പ്രിയ ഛാത്രാः, അദ്യ അഹം ഭൂസ്ഖലനസ്യ കാരണാനി തസ്യ പരിഹാരമാർഗാः इति विषये किञ्चित् वक्तुम् इच्छामि. अस्माकं जीवनस्य आधारः पर्यावरणमस्ति. यद् परितः अवस्थानं वायुः, जलं, मृत्तिका, वृक्षाः, पशवः, पक्षिणः च अस्मान् पोषयन्ति. तदेव पर्यावरणम् इति कथ्यते. यदि पर्यावरणे सम्यक् स्थितेः अभावः भवेत् तर्हि सम्पूर्णं जीवसृष्टिं सङ्कटः आविष्टुं शक्नोति. अतः अस्माभिः सर्वदा पर्यावरणस्य संरक्षणं करणीयम्. वयनाड देशे सम्भावित भूस्खलनम् अस्माकं केरळराज्यस्य जनानां कृते अत्यन्तं वेदनाजनकमेव अभवत्. सहस्राणां जनानां, पशूनां च जीवनं, सम्पत्तिं सर्वं च नष्टं कृत्वा आपदं वयं दृष्टवन्तः. अद्यत्वे अपि केरळदेशः स्वस्य प्रभावात् न पुनः उत्थापितः अस्ति. अनेनैव अद्य अस्माभिः भूस्खलनस्य विषये विस्तृतं विचारं कर्तुम् अपेक्षितम्. भूस्खलनं तु एकं प्राकृतिकं प्रकोपं भवति, यः न केवलम् अस्मानपि अस्माकं सम्पूर्णं पर्यावरणं सङ्कटे स्थापयति. भूस्खलनस्य कारणानि, परिणामाः तथा तस्य निवारणस्य उपायाः विषये अस्माभिः विशदं मननं करणीयम्. भूस्खलनं केन कारणेन भवति? मुख्यतः वृष्टिः, भूकम्पः, वनच्छेदनम्, असंयमितः निर्माणः तथा जलनिकायस्य अवरोधः च भूस्खलनस्य कारणानि भवन्ति. यदि पर्वतप्रदेशेषु वृक्षाः छिद्यन्ते तदा मृत्तिकायाः स्थिरता नश्यति, यद् कारणेन मृत्तिका नीचे पतितुं प्रारभते. एवं च अत्यधिकवृष्ट्या भूमिः जलसिक्तं भवति, यद् कारणेन मृत्तिकायाः स्थैर्यं नष्टं भवति. अनेन भूस्खलनं सम्भवति. भूकम्पस्य झटका अपि भूमेः स्थैर्यं नाशयति, यद् कारणेन भूस्खलनं भवति. भूस्खलनस्य परिणामाः अत्यन्तं विनाशकारी भवन्ति. पर्वतानां प्रदेशेषु, गृहेषु, मार्गेषु तथा कृषिक्षेत्रेषु अपारः विनाशः भवति. जनानां जीवनं सङ्कटे पतति, सम्पत्तिविनाशं गच्छति तदा पर्यावरणस्य अपि अपारः हानिः भवति. भूस्खलनं न केवलं मृत्तिकायाः स्थैर्यं नाशयति, अपि तु जलस्रोतसां मार्गमपि अवरोधयति, यद् कारणेन जलप्रवाहः विपरीतं भवति. तत्रापि समस्या भवति. भूस्खलनस्य निवारणाय केचन उपायाः अस्ति, यान् अवलोक्य वयम् एतां समस्यां निराकर्तुं शक्नुमः. मुख्यतः पर्वतानां प्रदेशेषु वृक्षारोपणम् अत्यन्तम् आवश्यकम् अस्ति. वृक्षाणां मूलानि भूमेः स्थिरतायाः कारणं भवन्ति. तेषां छायया जलस्य अत्यधिकं सञ्चयः अपि न भवति. तस्मात् वृक्षारोपणं भूस्खलनस्य निवारणाय अत्यन्तं प्रभावी साधनं भवति. तथा जलनियन्त्रणम् अपि करणीयम्. पर्वतप्रदेशेषु जलस्रोतसां सम्यक् प्रवाहः आवश्यकः अस्ति. जलनियन्त्रणाय बान्धाः, कृत्रिमजलाशयाः तथा जलनिकायाः निवारणाय विभिन्नाः उपायाः अपि करणीयाः. एतेन जलस्य अवरोधः न भवति, मृत्तिकायाः स्थैर्यमपि वर्धते. अस्माभिः अपि भूकम्पप्रवणप्रदेशेषु सावधानी पालनं करणीयम्. भवननिर्माणं सम्यक् प्रकारेण भूमेः स्थिरतायाः विचारं कृत्वा करणीयम्. यदि अस्माभिः सर्वैः सहकार्येण एते उपायाः पालनं क्रियते तर्हि भूस्खलनस्य निवारणम् अवश्यं भवति. अस्माभिः ज्ञातव्यं यद् भूमेः रक्षणं, वृक्षारोपणं, जलनियन्त्रणं च केवलं वर्तमानाय न अपि तु भविष्याय अपि आवश्यकं भवति. यदि वयम् एतत् कर्तव्यम् इति न पश्यामः तर्हि भविष्ये भूस्खलनस्य सङ्कटः अवश्यं भविष्यति. तस्मात् पर्यावरणस्य रक्षणाय, भूस्खलनस्य निवारणाय च अस्माभिः सर्वैः मिलित्वा प्रयत्नं करणीयम् इत्युक्त्वा अहं विरमामि. धन्यवादः. ഇതിൽ മനോഹരമായിട്ട് നിങ്ങൾക്ക് അവതരിപ്പിക്കാൻ സാധിക്കും. അപ്പോൾ ഇതൊരു സാമ്പിൾ മാത്രമാണ്, ഒരു മാതൃകയാണ്. എല്ലാവർക്കും ആശംസകൾ.